अथ श्रीमद्भागवत महापुराणं स्कन्दं 2 अध्यायं 7 श्लोकास् 1 to 15। अथ सप्तमोऽध्यायः। ब्रह्मोवाच यत्रोद्यत हि क्षितितलोद्धरणाय बिभ्रत् क्रौडीं तनुं सकलयज्ञमयीमनन्तः अन्तर्महार्णव उपागतमादिदैत्यं तं दंष्ट्रयाद्रिमिव वज्रधरो ददार। जातो रुचेरजनयत् सूयमान् सुयज्ञ आकूति सूनुरमरनाथ दक्षिणायां लोकत्रयस्य महती महरद्यदार्तिम् स्वायम्भुवेन मनुना हरिरित्यनूक्तः। जज्ञे च कर्दमगृहे द्विजदेवहूत्यां स्त्रीभिः समं नवभिरात्मगतिं स्वमात्रे ऊचे ययात्मशमलं गुणसङ्गपङ्कम् अस्मिन् विधूय कपिलस्य गतिं प्रपेदे। अत्रेरपत्यमभिकाङ्क्षत आह तुष्टो दत्तो मयाहमिति यद्भगवान् स दत्तः यत्पादपङ्कजपराग पवित्रदेहा योगर्धिम् आपुरुभयीं यदुहैहयाद्याः तप्तं तपो विविधलोक सिसृक्षया मे आदौ सनात् स्वतपसः स चतुस्सनोऽभूत् प्राक्कल्प सम्प्लवविनष्टमिहात्मतत्त्वम् सम्यग् जगाद मुनयो यदचक्षतात्मन् धर्मस्य दक्षदुहितर्यजनिष्ठमूर्त्यां नारायणो नर इति स्वतपः प्रभावः दृष्ट्वात्मनो भगवतो नियमावलोपम् देव्यस्त्वनङ्गपृतना घटितुं न शेकुः देव्यस्तु अनङ्गपृतना घटितुं न शेकुः कामं दहन्ति कृतिनो ननु रोषदृष्ट्या रोषं दहन्तमुत तेन दहन्त्यसह्यम् सोऽयं यदन्तरमलं प्रविशन् बिभेति कामः कथन्नु पुनरस्य मनश्रयेत विद्धः सपत्न्युदितपत्रिभिरन्तिराज्ञो बालोऽपि सन्नुपगतस्तपसेवनानि तस्मा अदाध्रुवगतिं गृणते प्रसन्नो दिव्यास्तुवन्ति मुनयो यदुपर्यधस्तात् यद्वेन मुत्पथगतं द्विजवाक्यवज्रविप्लुष्टपौरुषभगं निरये पतन्तम् त्रात्वार्थितो जगति पुत्रपदञ्च दुग्धा वसूनि वसुधा सकलानि येन नाभेरसा वृषभ आससु देवि सूनुः यो वै चचार समदृग् जडयोगचर्याम् यत्पारमहंस्यं ऋषयः पदमामनन्ति स्वस्थः प्रशान्तकरणः
परिमुक्तसङ्गः सत्रे ममास भगवान् हयशीरशाथो साक्षात् स यज्ञपुरुषस्तपनीयवर्णः छन्दोमयो मखमयो अखिलदेवतात्मा वाचो बभूवुरुशतीश्वसतोऽस्य नस्तः मत्स्यो युगान्तसमये मनुनोपलब्धः क्षोणीमयो निखिलजीवनिकायकेतः विस्रंसितान् उरुभये सलिले मुखान्मे आदाय तत्र विजहारः वेदमार्गान् क्षीरोदधौ अमरदानवयूथपानाम् उन्मथ्नताम् अमृतलब्धय आदिदेवः पृष्ठेन कच्छपवपुर्विदधार गोत्रम् निद्राक्षणो अद्रिपरिवर्तकशाणकण्डुः त्रैविष्टपोरुभयहास नृसिंहरूपम् कृत्वा भ्रमद्भ्रुकुटिदंष्ट्रकरालवक्त्रम् दैत्येन्द्रमाशु गदयाभिपतन्तमारात् ऊरौ निपात्य विददार नखैस्फुरन्तम् अन्तः सरस्युरुबलेन पदे गृहीतो अन्तः सरसि उरुबलेन पदे गृहीतो ग्राहेण यूथपतेरम्बुजहस्त आर्तः आहेदम् आदिपुरुषाखिललोकनाथ तीर्थश्रवश्रवणमङ्गलनामधेय